जय श्री राम। श्री राम रक्षा स्तोत्रम। राम रक्षा कवच की सिद्धि की विधि। नवरात्र में प्रतिदिन 9 दिनों तक ब्रह्म मुहूर्त में नित्य कर्म तथा आसनान आदि से निर्वित होकर शुद्ध वस्त्र धारण कर उसके आसन पर सुखासन लगाकर बैठ जाइए। भगवान श्री राम के कल्याणकारी स्वरूप में चित्त को एकाग्र करके इस महान फलदायी स्तोत्र का कम से कम 11 बार और यदि न हो सके तो 7 बार नियमित रूप से प्रतिदिन पाठ कीजिए। पाठ करने वाली की श्री राम की शक्तियों के प्रति जितनी अखंड श्रद्धा होगी उतना ही फल प्राप्त होगा। वैसे राम रक्षा कवच कुछ लंबा है पर इस संक्षिप्त रूप से भी काम चल सकता है। पूर्ण शांति और विश्वास से इसका जाप होना चाहिए यहाँ तक कि यह कंठस्थ हो जाए। विनियोग अस्य श्री राम रक्षा स्तोत्र मंत्रस्य बोधकौशिकः ऋषिः सीताय रामचन्द्रोः देवताः अनुष्टुपः छन्दः सीताः शक्तिः श्रीमान हनुमान श्रीकीलकं श्रीरामचन्द्रः प्रीत्यर्थेः राम रक्षाः स्तोत्रः जपे विनियोगः। ध्यानं ध्यायेदाह जानुबाहुं अधृतः सरः धनुषं अबोधः पदभासनस्थं पीतं वासं वासानं नवः कमलः अदलसपर्धीर्नेत्रः प्रसन्नम् अवामङ्गाः करुणः सीताः अमुखः कमलः मीरल्लोचनं हनीरदाभं नानाः अलङ्कारः दीप्तं अदधतः मोरुहजटाः मण्डलं रामचन्द्रं स्तोत्रं चरितं रघुनाथस्य शतः कोटिः प्रहविस्तरम् एकैः कमक्षरं पुंसां महापाताकः नाशनं धयातवाहनिलोतः पलशयामां रामं राजीवः लोचनं जानकीः लक्ष्मणोः पेतं जटाः मुकुन्दः मण्डितं सासीः तूणाः धनुर्वाणः पाणिः नक्तं चारान्तकम् असवलीलयाः जगत्राहतो अमावीर्भूतः मजं विभुं रामरक्षाः पठेतः प्राज्ञः अपापाघ्रिं सर्वः कामदां शिरो मेह राघवः पातुः बालं दशरथात्मजः कौसल्ययोः दृशयोः पातुः विश्वामित्रः प्रियः श्रुतिः घ्राणं पातुः मखः त्रात्राः मुखं सौमित्रिः वत्सलः जिह्वाङ्गः विधानिधिः पातुः कण्ठं भरतः वन्दितः सकन्धोः दिव्याः युधः अपातुः भुजोः भग्नेः सकारमुखः करौः सीताः पतिः पातुः हृदयं जमदग्नयः जितः मध्यं पातुः खरः धसवंशीः नाभिं जाम्बवः दाश्रयः सुगृहवेशः कटे पातुः असकीथनिः हनुमत्प्रभुः अरुहरधूप्तमः पातुः रक्षः कुल्लः विनाशः कृत जानुनिः सेतुः कृतः पातुः जङ्घेः दशमुखान्तकम् अपादः विभीषणः द्रियः पातुः रामः खिलं वपुः एतां रामः बलोपेतां रक्षां यः सुकृतिः पठेत् सह चिरायुः असुखिः पुत्रिः अविजयीः विनयीः भवेतः
पातालः भूतलवयोः माचाहरिण सचदध्वचारिणः अनः द्रष्टुहमपेह सक्ता सतेः रक्षितं रामः नामभिः रामेतिः रामभद्रेतिः रामचन्द्रेतिः वाह समरणः नरो न लिप्यते पापैर्भुक्तिः मुक्तिः च विन्दतेः जग जय त्रैकमन्त्रेण जग जय त्रैकमन्त्रेण रामः नाम्नानः विरक्षितम् अयकण्ठे धारयेकतस्य अकरसथः सर्वसिद्धादयः अवज्रः पङ्गजरः नामेदम् अयोः रामः कवचं समरेत् अव्याहताज्ञः सर्वत्र लभते जयः मङ्गलम् आदिः सौटहवानः यथा सौपनेः रामरक्षाहमिमांहरः तथा अखिलितः वानः प्राप्तः अप्रबुद्धदोह बुधकौशिकः आरामः कल्पः वृक्षाणां विरामः सकलात्पदाम् अभिरामः स्त्रीः लोकानां रामः श्रीरामानः सह नः प्रभोः तरुणोः रूपः सम्पन्नोः असुकुमारो महाबलोः अपुण्डरीकः विशालग्लाक्षोः अचिरः कृष्णाः निजाम्बरोः फलमूलाः शिनोः दान्तोः तापसोः ब्रह्मचारिणोः पुत्रोः दशरथसयतोः अभ्रात्रोः रामलक्ष्मणोः अशरणयोः सर्वशक्तवानां श्रेष्ठोः सर्वः धनुस्मतां रक्षः कुलनिहान्तारोः अत्रेताङ्गनोः रघुत्तमोः आस्तः सज्जदः धनुषाः विशुषपृषाः अवसवक्षया सुगः अनिषङ्गः सङ्गिनोः आरक्षणाय मम रामलक्ष्मणाः वज्रतः पथि सदैवः गच्छताम् सन्नादधः कवचेः खड्गेः अचापहवानः धरो युवाः अगच्छन्नः मनोरथानः अनसचः रामः पातु स लक्ष्मणः रामोह दशरथेः शूरोः लक्ष्मणानुचरो वरेः अकाकुतसखः पुरुषः स्फुर्णः अकौसल्ययोः रघुत्तमः अवेदान्तः वेदो यज्ञेशः अपुराणः पुरुषोत्तमः अजानके वल्लभः धीमानः अपरमेयः पराक्रमः इत्येतानि जपन् नित्यम् अमद्भक्तः श्रद्धयान्वितः अश्वमेधादिकं पुण्यं सम्प्राप्तो प्राप्नोति नः संशयः रामं दुर्वाहदलश्यामं पदवाक्षं पितवाससं सतुहवन्ति नामः वीर्धिर्वैर्याणः अतेह संसारिणीः ते संसारिणो नराः रामं लक्ष्मणः पूर्वजं रघुवरं सीतापतिं सुन्दरम् अकाकुतसथं करुणार्णवम् अगुणनिधिं विप्रप्रियं धार्मिकं राजेन्द्रं सत्यसङ्घं अदशरथतनयं श्यामलं शान्तः मूर्तिः अवेदं लोकभिरामं रघुकुलः तिलकं राघवं रावणारिणरिमः रामाय रामभद्राय रामचन्द्राय वेधसे रघुनाथाय नाथाय सीतायाः पतये नमः श्रीराम राम रघुनन्दन राम राम श्रीराम राम भरताग्रजः राम राम श्रीराम राम रणकर्षकर्कषः राम राम
श्रीराम शरणं भव राम राम। श्रीरामचन्द्रः चरणौ मनसाः स्मरामि। श्रीरामचन्द्रः चरणौ वचसाः गृह्णामि। श्रीरामचन्द्र रणौ शिरसाः नमामि। श्रीरामचन्द्रः चरणौ शरणं प्रपद्ये। माताः रामो पिताः रामचन्द्रः स्वामी रामो मत्सखाः रामचन्द्रः। सर्वस्वङ्गमेह रामचन्द्रो दयालुः। नारायण जानेह नैव जाने न जानेह। दक्षिणे लक्ष्मणो यस्य वामे च जनकात्मजाः। अपुतरो मारुतिर्यशयः अतं वन्दे रघुनन्दनं। लोकाभिरामम् अरुणारङ्गधीरं राजीवनेत्रं रघुवंशनाथं। करुणायरूपं करुणाकरं तं श्रीरामचन्द्रं शरणं प्रपद्ये। मनोजवं मारुततुल्यवेगं जितेन्द्रियं बुद्धिमतां वरिष्ठं। वातात्मजं अवानरयुध्यमुख्यं श्रीरामदूतं शरणं प्रपद्ये। पूजन्तं राम रामेति मधुरं मधुराक्षरम्। आरुह्य कविताः शाखां वन्देह वाल्मीकिः कोकिलम्। आपदाहमपहर्तारम् अदातारं सर्वः सम्पदां। लोकाभिरामं श्रीरामं भूयो भूयो नमाम्यहम्। वर्जनं भवद्बीजाः नामर्जनं असुखसम्पदां। तर्जनं यमः दूतानां राम रामेति गर्जनं। रामो राजमणिः सदा अविजयतेह रामं स रमेशं भजेह। रामेणाभिहताः निशाः चरः च मोह रामाय तस्मै नमः। रामाः नानासीतः परायणम् अपरः रामस्य दासोऽस्म्यहम्। रामेह चित्तलयः सदा भवतु मे भोः। रामः मामुदधरः। राम रामेति रामेति रमे रामेह मनोरमेह। असहस्रः नामः तत्तुल्यं रामः नामः वराननेः। इति श्री बुधकौशिकः मुनिः वीरः चित्तं श्रीरामः रक्षा स्तोत्रं सम्पूर्णं। जय